धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणामाचार्य महतीं च मुं व्यूढं द्रुपदपुत्रेण तव शिष्येन धीमता अत्रासुरामहे श्वासा भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः धृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित्कुन्तिभोजश्च सेव्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्ता उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथः अस्माकं तु विशिष्टाये तान् निबोध द्विजोत्तमा नायिका मम सैन्यस्य संज्ञार्थं तान् ब्रवामि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिं जयः अश्वत्थामा विकर्णश्च सौमदत्तस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्यन्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागामवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादं विमोद्युच्चैः शङ्खं दद्मौ प्रतापवान् तथा शङ्खाश्च पनावानाकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मूलोऽभवत् ततः श्वेतैर्हयैर्युक्ते महती स्यान्तरे स्थितौ माधवः पाण्डवाश्चैव दिव्यशङ्खौ प्रदद्मतुः पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मावृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सत्यकिश्च पराजिताः द्रुपदो द्रुपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खं दद्मौ पृथक्पवान् सघोषदातराष्ट्राणां हृदयानि विदारयत् नाभश्च पृथिवीं चैव तुमुलोऽभ्यनुनादयान् अतः व्यवस्थितान् दृष्ट्वा दातराष्ट्रान् कपिध्वजः प्रवृत्ते षष्ठसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इहमाद आह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत यावदेतान् निरीक्षेऽहं योद्धुकामानवस्थितान् कैमया सह योधाव्याम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहं एतेऽत्र समागताः दाताराष्ट्रस्य दुर्बुद्धिर्युद्धे प्रिया चिकीर्षवः सञ्जय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयति व्रतोत्तमम् भीष्मद्रोण प्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरु इति तत्र पश्चान् स्थितान् पार्थ पितॄन् पितामहान् आचार्यान् वटलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा स्वसुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्षास कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परया विष्टो विशदन्निरमब्रवीत अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समपस्थितं सिद्धन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते गण्डीवं संसते हस्तात् त्वक्चैव परिदाह्यते
न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयो न पश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं न राज्येन गोविन्द किं भोगे जीवितेन वा येषाम् अर्थे काङ्क्षितं नो राज्यं भोगसुखानि च ता इमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्य पितरः पुत्रास्तथैव च पितामहः मधुलः स्वासुरः पौत्रः श्यालः सम्पन्नस्तथा एतानाहन्तुमिच्छामि ज्ञात्वापि न सूदन अपि त्रैलोक्यराजस्य हेतुः किं नो मही कृते निहत्या दातराष्ट्रान्नः का प्रीतिः स्यात् जनार्दन पापमेवाश्रयेरस्मान् हत्वैतान् दतायिनः तस्मान्नार्हा वयं हन्तुं दातराष्ट्रान् सबन्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येते न पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कथं नाज्ञेयमस्माभिः पापालस्मान् निवर्तितुं कुलक्षयकृतं दोषं प्रापस्याद्भ्यो जनार्दन कुलक्षये प्रणश्यन्ति कुलाधर्मः सनातनः धर्मे नस्ते कुलं कृत्स्नम् अधर्मो विभवत्युत अधर्माभवत् कृष्ण प्रदुष्यन्ति कुलश्रियः श्रेषो दुष्टेषु वर्ष्णेय जयाते वर्णशङ्करः शङ्करो नरकायैव कुलज्ञानं कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोकक्रियः दोषैरेतैः कुलज्ञानं वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च सात्वताः उत्सन्ना कुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवत्युत्योना सुश्रमा अहो बत महत्पापं कर्तुं व्यवसिता वयं राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यदि मामप्रतीकारम् असहस्रं सहस्रपाणयाः धातराष्ट्रारणे हन्युस्तन्मे क्षमातरं भवेत् सञ्जयोवाच एवमुक्त्वार्जुनः सङ्ख्ये रतोपस्तात् उपस्फुटात् विसृज्य सहस्रं चापं शोकसंविघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। सांख्ययोगः। सञ्जय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णकुलेक्षणं विषीदन्तं मिरं वाक्यमुवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकस्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यमकीर्तिकरमर्जुन क्लैब्यं मास्मगमः पार्थ नैतत्त्वय्युपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप। अर्जुन उवाच दोषैरेते कुलग्रानं वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्मश्च सात्वताः उत्सन्ना कुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवेत्युनु सुश्रुमा। अहो बत महत्पापं कर्तुं व्यवसिता वयं राज्याद्यसुखलोभेन हन्तुं स्वजनमुद्यताः कथा भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन ईशुभिः प्रतियोत्स्यामि पूजार्हा वायुसूदन गुरून् आहत्वा हि महानुभावान् श्रेयो भोक्तुं वैक्ष्यमपि हलोके हत्वा च कामांश्च हैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतद्विद्वा कतरन्नो गरीयो यद्वाचनि जयेम यदि वा नो जयेयुः यानेव हत्वा न जिजीविषामः तेव स्थिता प्रमुखे धातराष्ट्राः कार्पण्यदोषोपहतः स्वभावाः पृच्छामि त्वं धर्मसम्मूढचेताः
विहिताः यत्रेयस्यानिष्ठितं ब्रूहि तन्मे शिष्यस्तेऽहं सारिमां त्वं प्रपन्नम् न हि प्रपश्यामि ममापनोद्यात् यच्चोकमुच्चोषणमिन्द्रियाणाम् अवाप्यभूमाम् असपत्नं रुद्धं राज्यं सुराणाम् अपि चाधिपत्यम् सञ्जय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तप तयोत्सैति गोविन्दम् उक्त्वा तूष्णीं बभूवः तमुवाच ऋषिकेशः प्रहासन् इव भारत सेनयोरुभयोर्मध्ये विसदन्तमिदं वचः श्रीभगवानुवाच असोचन् अन्वसोचस्त्वं प्रज्ञावादांश्च भाससे गतासून् अगतासूंश्च नानुशोचन्ति पण्डिताः न त्वेऽहं न जातुनासां न त्वं नेमे जनाधिपः न चैव न भविष्यामः सर्वे वयं मता परम् देहिनोऽस्मिन् यथा देहे कौमारं यन्वनं जरा तथा देहान्तरा प्राप्तिर्धीरस्तत्र न मुह्यति मात्र स्पर्शास्तु कौन्तेय शीतोष्णा सुखदुःखदाः आगमापायिनो नित्यः तं शिक्षस्व भारत यं हि न व्यथयन्ते ते पुरुषं पुरुषसव समदुःखसुखं धीरं सौमृतत्वाय कल्पते न सदा विद्यते भावो न भवो विद्यते सदः उभयोरपि दृष्टोऽन्तस्तोऽन्ययोस्तत्त्वदर्शिभिः अविनाशी तु तद्विद्धि येन सर्वम् इदं तदं विनाशमव्ययस्य न कश्चित् कर्तुमर्हति अन्तवन्ता इमे देहा नित्यस्योक्तः शरीरिणः अनासीनो प्रमेयस्य तस्माद्युद्धस्व भारत या एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ नाविजानीतो नायं हन्ति न हन्यते न जयते म्रियते वा कदाचिन् नायं भूत्वा पविता वा न भूया अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं य एनं मजमव्ययं कथं स पुरुषः पाठकं गतयति हन्तिकं वसामि जीर्णन यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि न चैनं चिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोष्याति मरुतः अच्छेद्योयो अहंद्योयम् अक्लेद्यो शोष्य एव च यतः सर्वगतस्थाणुर् अचलोऽयं सनातनः अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं न शोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैनं शोचितुमर्हसि जातस्य हि ध्रुवोर्मृत्युर्ध्रुवं जन्मामृतस्य च तस्मादपि अपरिहार्येत्रे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तामद्यानि भारत अव्यक्तान्निधनन्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवत् वदति तथैव चान्याः आश्चर्यवत् चैनम् अन्यः शृणोति श्रुत्वात्येनं वेद न चैव कश्चित् देहि नित्यमवद्योऽयं देवेश्वर्यस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्मम् अपि चावेक्ष न विकम्पितुमर्हसि धर्म्याद्य युद्धश्रेयोऽन्यात् क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारम् अपावृतं सुखिनः क्षत्रियः पाठा लभन्ते युद्धमीदृशम् अथ चेत् त्वम् इमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापम् अवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति देव्ययं सम्भवावितस्य च कीर्तिर्मरणाद् अतिरिच्यते बाह्यादानादुपरतं मन्यस्यन्ते त्वं महारथाः येषां च त्वं बहुमातो भूत्वा यस्य शिलागवम् आवच्चावादंश्च बाहून् वदिष्यन्ति तथावितः निन्दन्तस्तव सामर्थ्यं ततो दुःखातरं नु किं हातो वा प्राप्स्यसि स्वर्गं चेत्वा वा भोक्ष्यसे महीं तस्मात् उत्तिष्ठ कौन्तेय योद्धाय कृतनिश्चयः सुखदुःखे समाकृत्य लभालाभौ जयाजयौ ततो योद्धाय युज्यस्व नैवं पापम् अवाप्स्यसि एषा ते विहिता सांख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो यया पाठ कर्मवन्तं प्रहर्यसि
नेहा विक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमपि सधर्मस्य त्रयते महतो अभयात् व्यावसायात्मिका बुद्धिरेकेह कुरु नन्दना बहुशाखा ह्यनन्तश्च बुद्धायो व्यावसायिनां या इमं पुष्पितं वाचं प्रवाद्यन्त्या विपश्चितः वेदारतः पाठा नान्यान् अस्तीति वादिनः कामात्माना स्वर्गपारा जन्म कर्म फलाप्रतिं क्रियाविशेषबहुलां भोगेश्वर्या गतिं प्रति भोगेश्वर्य प्रसक्तानां तया प्रहृतचेतसां व्यवसायात्मिका बुद्धिः समादौ न विधीयते त्रैगुण्यविषया वेदा निष्त्रैगुण्योपवर्जना निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावान् अर्थाः उदापाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्रह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन कर्मफलहेतुर्भूत् मा ते सङ्गोऽस्तु कर्मणि योगस्थ कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्योऽसमाभूत्वा समत्वं योग उच्यते दुरेनाह्यावरं कर्म बुद्धियोगा धनञ्जय बुद्धौ शरणम् अन्विञ्च कृपाणः फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृत दुष्कृते तस्मात् योगाय युज्यस्व योगकर्मसु कौशलम् कर्म बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पादं गच्छन्त नामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरस्यति तदा गन्तासि निर्वेदं श्रोत्याव्यायासि श्रुतस्य च श्रुते विप्रातिमपन्नाते यदा स्थास्यति निश्चला समाधाव अचला बुद्धिस्तदा योगम् अवाप्स्यसि अर्जुन उवाच स्थिता प्रज्ञा सका वासा समाधिस्तस्य केशव स्थिता किं प्रभासेत किम् अस्थिता व्रजेत किं श्रीभगवानुवाच प्रजहाते यदा कामान् सर्वान् पाठा मनोगतान् आत्मन्येवात्मना तुष्टः स्थिता प्रज्ञस्तदोच्यते दुःखेष्वानुद्विग्नमानाः सुखेषु विगताः स्पृहः वितरागाभया क्रोधाः स्थितादिर्मुनिरुच्यते यः सर्वत्रानभिस्नेहास् तत्तत्प्राप्य शुभाशुभं नाभिनन्दन्ति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहारते चायं कुर्मोऽङ्गानीव सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निहारस्य देहिनः रसो वर्ज्यं रसोऽप्यस्य परं दृष्ट्वा निवर्तते ततो ह्यापि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसवं मनः तानि सर्वाणि संयम्य युक्त आसीत् मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गस्तेषुपजायते सङ्गात् सञ्जायते कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशर्पणस्यति रागद्वेषो विमुक्तैस्तु विषया इन्द्रियैश्चरन् आत्मा व्यास्यर्विधेयात्मा प्रसादम् अधिगच्छति प्रसादे सर्वदुःखानां हानिर्न अस्योपजायते प्रश्नाना चेतसो ह्यासो बुद्धिपर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न च युक्तस्य भावना न च भावायतः शान्तिरसन्तस्य कुतः सुखम् इन्द्रियाणां हि चारातं यन्मनो नो विधीयते तदस्य हरति प्रज्ञं वयो नावमिवम्बसि तस्मात् यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता यानि सा सर्वभूतानां तस्य जगति संयमी यस्यां जगति भूतानि सा निष्ठा पश्यतो मुनेः अपूर्यमानम् अचला प्रतिष्ठं समुद्रम् आपः प्रविशन्ति यद्वात् तद्वात् कामायं प्रविशन्ति सर्वे सा सन्तिमाप्नोति न कामकानि विहाय कामान्
अन्याः सर्वान् पूर्णांश्चराति निःस्पृहः निर्ममो निरहङ्कारः ससन्तिम् अधिगच्छति एषा ब्रह्मी स्थिता पाठा नैनं प्राप्य विमोह्यति स्थित्वैस्याम् अन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन सांख्ययोगो नाम द्वितीयोऽध्यायः अथ तृतीयोऽध्यायः कर्मयोगः अर्जुन उवाच जायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्माणि घोरे मां नियोजयासि केशव व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मेतदेकं वाद निश्चित्य येन श्रेयोऽहमाप्नुयाम् श्रीभगवान् उवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन सांख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भान् नैष्कर्म्यं पुरुषोऽश्नुते न च संन्यासनात् एव सिद्धिं समाधिगच्छति न हि कश्चित् क्षणमपि जातो तिष्ठति कर्मकृत् कार्यते ह्यवसः कर्म सर्वः प्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य या अस्ते मनसा स्मरन् इन्द्रियान् विमूढ्यात्मा मिथ्याचारः स उच्यते यस्त्वान् इन्द्रियाणि मनसा नियम्यायाभतेरुर्जुन कर्मेन्द्रिय कर्मयोगम् असक्तः स विशिष्यते नियतं कुरु कर्म त्वं कर्मजायो ह्यकर्मणः शरीरा यत्रपि चाते न प्रहस्येत् अकर्मणः यज्ञात् तत्कर्मणोऽन्यत्र लोकान्यं कर्मबन्धनाः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर सह यज्ञ प्रजा सृष्ट्वा पुरोवजा प्रजापतिः अनेन प्रासविद्विस्वाद्यम् एषो वोस्त्वा इष्टकामदो देवान् भावयता तेन ते देवा भावयन्तु वाः परस्परं भावयन्ताः श्रेयः प्रापरम् अवाप्स्यत इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः ते दत्तान् अपराधेभ्यो यो भुङ्क्तेस्तेन एव सः यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः पूजन्ते ते उत्वगं पापा ये पश्चान्त्यात्मकारणात् अन्नात् भवन्ति भूतानि पार्जन्यात् अन्नसम्भवः यज्ञात् भवति पार्जन्यो यज्ञकर्म समुद्भवः कर्म ब्रह्मोपवं विद्धि ब्रह्मस्कार समुद्भवं तस्मात् सर्वप्रथमं ब्रह्म नियतं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति हयः अगाह्योरिन्द्रियार्मो मोघं पार्थ स जीवति यस्त्वात् पारतिरेव स्यात् आत्मा तृप्तश्च मानवाः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृतेनेतो न कृतेन च काश्चन न च सर्वभूतेषु कश्चित् अर्थव्यपाश्रयः तस्मात् असक्तः सततं कार्यं स कर्म समाचरम् असक्तो ह्याचरन् कर्म परम् आप्नोति पुरुषः कर्मण्यैव हि संसिद्धम् अस्थितः जनकादयः लोकसङ्ग्रामम् एवापि समापस्यान् कर्तुमर्हसि यद्यद् आचरति श्रेष्ठस्तत्तद् एवेतरोचनः स यत् प्रमाणं कुरुते लोकस्तद् अनुवर्तते न मे प्रातःस्थिति कर्तव्यं त्रिषु लोकेषु किञ्चन नानावाप्तमवर्तव्यं वर्त एव च कर्मणा यदि ह्याम् न वर्तेयं जातो कर्मण्यतान्त्र्यः मम वर्त्मानुवर्तन्ते मनुष्यः पार्थ सर्वशः उत्सीदयोरिमे लोका न कोड्यं कर्म चेदहं शङ्करस्य च सकर्तस्याम् उपान्हन्यम् इमः प्रजाः सक्ता कर्मण्यविध्वंसो यथा कुर्वन्ति भारत कोड्याद् विध्वंसता सक्ता चिकित्सुर्लोकसङ्ग्रमं न बुद्धिभेदं जनयेत् अज्ञानं कर्म संगीनं जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरान् प्रकृते क्रियमाणानि गुणे कर्माणि सर्वशः अहंकारा विमोदात्मा कर्ताहं
इति मन्यते तत्त्वा वित्तो महाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृतेर्गुणसम्भूतः सजन्ते गुणकर्मसु तदा कृत्स्नविदो बन्धान् कृत्स्नवा विना विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निरास्य निर्ममो भूत्वा युध्यास्वा विगतस्वरः ये मे मतम् इदं नित्यम् अनुतिष्ठन्ते मानवाः श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः ये त्वेतदभ्यसूयन्तो नानुतिष्ठन्ते मे मतम् सर्वज्ञानविमूढांस्तान् विधिनष्टान् अचेतसः सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि प्रकृतिं यन्ति भूतानि निग्रहः किं करिष्यसि इन्द्रियार्थ्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्नावासमगच्छे तौ हस्या परिपन्तिनौ श्रेयान् स्वधर्मविगुणः परो धर्मात् स्वनुष्ठितः स्वधर्मे निधनं श्रेय परो धर्मात् भवायवाः अर्जुन उवाच अतः केन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छन् अपि वैष्णव बलाद् इव नियोज्यतः श्रीभगवानुवाच काम एषा क्रोध एषा राजा गुणसमुद्भवः महासानो महापाप्ना विद्येनम् इह वर्णिनं धूमेन विरते वाह्निर् यथादर्शो मलेन च यतोल्बेनावृता गर्भास्तथा तेनैदमावृतं ज्ञानम् एतेन ज्ञानिनो नित्यं वारिणा कामरूपेण कौन्तेय दुष्परेण नलेन च इन्द्रियाणि मनोबुद्धिरस्याधिष्ठानमुच्यते एतद्विमोहयत्येषा ज्ञानम् आवृत्य देहिनम् अतस्मात् त्वम् इन्द्रियान् यादौ नियम्य भरतर्षभ पाप्मानं प्रजह्येन ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुर् इन्द्रियार्थेभ्यः परं मनसस्तु परा बुद्धिः यो बुद्धेः परतस्तु सः एवं बुद्धेः परं बुद्ध्वा संस्थाप्यानात्मना जाहि शत्रुं महाबाहो कामरूपं दुरासदम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः। ये दे दो सबको बैठने के लिए और आगे आ जाओ। अथ चतुर्थोऽध्यायः ज्ञानयोगः। श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययं विवस्वान्मनवे प्राह मनोरिक्ष्वाकवे ब्रवीत् एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः सकलनेहेह महता योगो नष्टः परन्तप स एवायं मया तेज योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथं ह्येतद्विजानीयं त्वमतो प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेद परन्तप अथापि सन्नव्यक्ताम भूतानामीश्वरोऽपि सम्प्रकृतं स्वामधिष्ठाय सम्भाव्य जन्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अद्भुतानं धर्मस्य तदात्मानं सृजाम्यहम् परित्यानाय साधूनां विनाशाय चतुष्कृतं धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। जन्मकर्मा च मे दिव्यमेवं यो विद्धि तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामिति सोऽर्जुन। वितरागभया क्रोधः मन्मया मामुपाश्रितः बहवो ज्ञानतपसा भूता मद्भावमाश्रितः ये मां प्रपद्यन्ते तं सदैव भजाम्यहं मम वर्तमानवर्तन्ते मनुष्यपादसर्वसः कंशतः कर्मणं सिद्धिं यजन्त इह देवतः क्षिप्रं हि मनसे लोके सिद्धिर्भवति कर्मजा चतुर्वर्ण्यं मया सृष्टं गुणः कर्म विभागसः तस्य कर्तारमपि मम विद्यकर्तारमव्ययं नामं कर्माणि लिप्यन्ते नामे कर्मफले स्पृहा इति मम योऽभिजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वत् अपि मुमुक्षुभिः कुरु कर्मेव तस्मात् त्वं पूर्वे पूर्वतनं नु किं कर्मेति कावयोऽप्यत्र मोहितः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे सुभात् कर्म
कर्मणो ह्यापि बोधव्यं बोधव्यं च विकर्मणः अकर्मणश्च बोधव्यं गहना कर्मणो गतिः कर्मण्यकर्मणः पश्येत् कर्मणि च कर्मया स बुद्धिमान् मनुष्येषु स युक्तः कृष्णकर्मकृत् यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमहोपण्डितं बुधाः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्याभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराश्रयचित्तात्मा त्यक्त्वा सर्वपरिग्रहः शरीरं केवलं कर्म कुर्वन् नप्नोति किल्बिषम् यदृच्छलाभसन्तुष्टो दण्डावितो विमत्सरः शरीर समसिद्धौ सिद्धौ च कृत्वापि न निबध्यते गतासङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मर्पणं ब्रह्महाव्य ब्रह्मज्ञ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना दैवमेव अपरे यज्ञं योगिनः पर्यवासरे ब्रह्मज्ञपरे यज्ञं यज्ञेनैवोपजुह्वति श्रोतादिनेन्द्रियान् यने सम्यग्मानेषु जुह्वति शब्दादिविषयान् अन्य इन्द्रियाज्ञेषु जुह्वति सर्वाणि इन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयम्य योगानो जुह्वति ज्ञानदीपिते द्रव्ययज्ञस्तपो यज्ञ योगयज्ञस्त चापरे स्वाध्यायज्ञानयज्ञश्च यत्र संसिदावृतः अपने जुह्वति प्राणं प्राणाय प्राणे प्रतापरे प्राणापानागतिरुद्ध्वा प्राणायामपरायणः अपरे नित्याहाराः प्राणं प्राणेषु जुह्वति सर्वेऽप्येते यज्ञवेदो यज्ञसाभिकल्मषः यज्ञस्थितामृतः भोजयन्ति ब्रह्मा सनातनं नायं लोकस्य नाज्ञस्य कुदन्यकुरसोत्तमः एवं बहुविरा यज्ञविधाता ब्रह्मणोमुखे कर्मजन्विदितं सर्वन् एवं ज्ञात्वा विमोक्षसे श्रेयन् द्रव्यमयाद् यज्ञात् ज्ञानायज्ञः परन्तप सर्वं कर्माखिलं पाठ ज्ञाने पारि समाप्यते तद्विद्ये प्रणिपातेन परिप्रश्नेन सेवया उपदेक्षन्ते ते ज्ञानं ज्ञानिरस्तत्त्वदर्शनः यज्ञत्वानापुनर्मोहम् एवं यस्यासि बान्धव येन भूतान् शेषाणि रक्षन्त्यात्मतोमयि अपि चैरासि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञात्वा फलेनैव विजीर्णं सन्तरिष्यसि यतैदांसि समग्रोऽग्निर्भस्मसत्कुरुते तदा ज्ञानाग्निदग्धकर्माणं भस्मसत्कुरुते तथा न हि ज्ञानेन सदृशं भवित्रम् इह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मानि विन्दति श्रद्धवल्लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परं सन्तिम् अचिरेणाधिगच्छति अग्नशस्त्रादरा नष्टा संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसंन्यस्तकर्माणं ज्ञानसञ्चिन्न संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मात् अज्ञानसम्भूतं हृत्स्थं ज्ञानासीनात्मनः चित्वैनं संशयं योगमधिष्ठोदिष्ठ भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानयोगो नाम चतुर्थोऽध्यायः अथ पञ्चमोऽध्यायः कर्मसन्न्यासयोगः अर्जुन उवाच सन्न्यासं कर्मणं कृष्ण पुनः योगं च संशयी यत्र एतयोरेकं तन्मे ब्रूहि सुनिश्चितं श्रीभगवानुवाच संशयस्य कर्मयोगश्च निःश्रेयसाकरावुभौ तयस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते ज्ञेयस्य नित्यसन्न्यासे यो न द्वेष्टि न काङ्क्षति नेद्वन्द्वो हि महाबाहो सुखं बन्धत् प्रमुच्यते सांख्ययोगो पृथक् बालः प्रवदन्ति न पण्डिताः एकमप्यसितः सम्यक् उभयोर्विन्दते फलम् यत्साङ्ख्ये प्राप्यते स्थानं तद्योगेरपि गम्यते एकं सांख्यं च योगं च यः पश्यति स पश्यति संन्यासस्तु महाबाहो दुःखमप्तमयोगतः योगयुक्तोर्मुनिर्ब्रह्मा नाचिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विशुद्धात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नापि न लिप्यते नैव किञ्चित् करोमीति युक्तमन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् आस्नान् गच्छन् स्वपन् स्वसन् प्रलापन् विसृजन् गृह्णन् उन्मीषन् निमिषानपि इन्द्रियादिन्द्रियार्थेषु वर्तन्त इति धारयान् ब्रह्मण्यादाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यतेन स पापेन पद्मपत्रमिवम्बसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशोधये युक्तः कर्मफलं त्यक्त्वा सन्तिमप्नोति नैष्ठिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते
वर्तते सर्वकर्माणि मानसा सन्न्यस्ते सुखं वसि नवद्वारे पुरे देहि नैव कुर्वन्न कारयान् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभवस्तु प्रवर्तते नादते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं कर्म तेन मोह्यते जन्तवः ज्ञानेनात्तदज्ञानं येषां नाशितमात्मनः तेषाम् अधीत्यवज्ञानं प्रकाशयति तत्परम् तद्बुद्ध्यस्तदात्मानः सन्निष्टस्तत्परायणः गच्छन्त्या पुनरावृत्तिं ज्ञानान्युद्धकल्मषः विद्याविनाय सम्पाने ब्रह्मणे गाविहस्तिनि सुनि चैवासुपाके च पण्डितः समदर्शनः यहैव त्यजितः सर्गो येषां सम्यस्तं मनः तेनो संहि समं ब्रह्म तस्मात् ब्रह्मादिते स्थितः न प्रहस्य प्रियं प्राप्य नोद्विजय प्राप्य च प्रियं स्थिरा बुद्धिरसन्मोद ब्रह्मविद् ब्रह्मदि बाह्यास्पदस्य सक्ताम विन्दत्यात्मानि यत्सुखं स ब्रह्मयोगयुक्तात्मा सुखं मक्षयमश्नुते एहि सम्पर्शजा भोगा दुःखयोनाय एतते आद्यन्तावन्तः कौन्तेय फले सक्तो निबध्यते शक्नोति हैव यस्सोदं प्रक्शरीरा विमोक्षणात् कामक्रोधभवं वेगं सयुक्तः स सुखी नरः योऽन्तः सुकोन्तरा राम सतन्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति नो लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषः चिनद्वैधायतात्मानः सर्वभूता हि चेतः कामक्रोधो विमुक्तानं यातिनं यदचेतसम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनं स्पर्शं कृत्वा बहिर्बाह्यं चक्षुश्चैवन्तरे प्रभुः प्रभापानौ समौ कृत्वा नाशयाभ्यन्तचारिणौ यतेन्द्रिया मनोबुद्धिर्मुनिर्मोक्षपरायणः विगते च भयक्रोध यः सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमुच्यति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः अथ षष्ठमोऽध्यायः आत्मसंयम्ययोगः श्रीभगवानुवाच अनश्चितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासे च योगे च नानिराज्ञे न चक्रियः यं सन्न्यासमिति प्राहुर्योगं तं वेत्ति पाण्डव न ह्यसन्न्यस्तसङ्कल्पो योगी भवति कश्चन आरुरुक्षोर्मणिर्योगं कर्मकारणमुच्यते योगारूढस्य तस्यैव समकारणमुच्यते यदा हीनेन्द्रियार्थेषु न कर्मस्वानुसज्जते सर्वसङ्कल्पसन्न्यासे योगारूढस्तदुच्यते उद्धरेदात्मनात्मानं नात्मानं अवसादयेत् आत्मैवाम्यात्मनो बन्धुरात्मैवरिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मनाजिरः अनात्मनश्च शत्रुत्वे वैत्यात्मनैव शत्रुवत् जीजात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्चनः सुफ्रन्मृत्तारुदासेन मध्यस्थद्वेषबन्धुषु साधुषु विचपापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततम् आत्मानं रहस्यस्थितः एकाकी यदचित्तात्मा निराशेरपरिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरम् आसनमात्मनः नत्युच्चितं नातिनीचं च लागिञ्जिनः कुशोत्तरम् तत्रैकं मनः कृत्वा यथा चित्तेन्द्रियक्रियः उपविश्य शरीरे युञ्जान् योगमात्मा विशोधये समं कायशिरोग्रीवं धारयन् अचलं शिरः सम्प्रेक्ष्यनाशकाग्रं स्वं दृष्टानावलोकयन् प्रशान्तात्मा विगतभिर्ब्रह्मचारी व्रते स्थितः मनः संयम्य मच्चित्त युक्त आसीत् मत्परः युञ्जन् एवं सदात्मानं योगान् योगी नियतमानसः सन्तं निर्वाणपरमं न मत्संसमारिगच्छति नाट्यस्तदस्तु योगोऽस्ति न चैकान्तम् अनस्ततः न चाति स्वाम्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनयतं चित्तमात्मन्येवावतिष्ठति निःस्पृहः सर्वकामेभ्यो युक्त इत्युच्यते तदा यथा दीपो निवातस्थो निङ्गते सोपमस्मृतः योगिनो यदचित्तस्य युञ्जतो योगमात्मनः यत्र परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तिष्ठति सुखम् अत्यन्तिकं यतत् बुद्धिग्राह्यमितीन्द्रियं वेत्ति यत्ता न चैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यते नारिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या दुःखसंयोगवियोगं योगसंवृतं स निश्चयेन युक्तव्यो योगो निर्विण्णचेतसा
सङ्कल्पप्रभवान् कामां त्यक्त्वा सर्वान् अशेषतः मनसैवेन्द्रियग्रामं विषयम् असमन्ततः शनैः उपरमेन् बोध्या ऋतिगृहीतया आत्मसंस्तम्भना कृत्वा न किञ्चित् अपि चिन्तयेत् यतो निश्चलते मानश्चञ्चलमस्थिरं ततस्ततो नियम्यैतान् आत्मन्येवावसंनयेत् प्रशान्तमनसं येनं योगिनं सुखमुत्तमम् उपैति सन्तराजसं ब्रह्मभूतं कल्मषं योञ्जन्नेवं सदात्मानं योगी विकृतकल्मषः सुखेन ब्रह्मसंस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चापदे ईक्षते योगयुक्तात्मा सर्वतः समदर्शिनः यो मम पश्यति सर्वत्र सर्वं चापदि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रदर्शति सर्वभूतस्थितं यो मम भजत्येकत्वमस्थितः सर्वथा वर्तमानोऽपि स योगी मयि आत्मपान्येन सर्वत्र समं पश्यति योजना सुखं वायादि वा दुःखं स योगी परमोमुतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः सम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् संसराम् चञ्चलं हि मनः कृष्ण प्रमाति बलवद्रुतं तस्याहं निग्रहं मन्ये वायुरिव सुदुष्करम् श्रीभगवानुवाच असंशयं महाबाहो मनोनिग्रहं चलम् अभ्यसेनात् कौन्तेय वैराग्येन च गृह्यते असंयत्मन्मना योगो दुष्प्राप इति वेबतिः पश्यन्मना तु यतता साख्यवाप्तमुपायतः अर्जुन उवाच अयति श्रद्धयोपेतः योगच्चलितमानसः अप्राप्तयोगसंसिद्धिं कं गतिं कृष्ण गच्छति कच्चिन्नोपैर्विभ्रष्टचिन्नाप्राप्तिर्विनश्यति अप्रतिष्ठो महाबाहो विमोदो ब्रह्मणपति एतान् संशयं कृष्ण चित्तमहर्षशेषतः तुरन्यसंशयस्य चेतन्नो हि उपपद्यते श्रीभगवानुवाच पाठनैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतं तात गच्छति प्राप्य पुण्याकृतं लोकान् उषित्वा शाश्वती सबः शुचीनं श्रीमतं गेहे योगो भ्राष्टो विजायते अतः वा योगिनमेव कुले भावति देमतम् एतद्देदुर्लभतारं लोके जन्म यदीदृशम् तत्र तं बुद्धिसंयोगं लभते पूर्वदेहिकं यदते च ततो भूय संसिद्धौ कुरु नन्दन पूर्वव्यासेन तेनैव ह्रियते यावसोऽपि स जिज्ञासुरपि योगस्य शब्दः ब्रह्माति वर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्धकल्पसः अनेकजन्मसंसिद्धः सतो यति परं गतिम् तपस्विभ्योऽधिको योगी ज्ञानेभ्योऽपि मतोऽधिकः कर्मिभ्यष्टाधिको योगी तस्मात् योगी भवार्जुन योगिनमपि सर्वेषां मद्गतेरान्तरात्मना श्रद्धवान् भजते यो मां समे युक्ततमो मतः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयम्ययोगो नाम षष्ठोऽध्यायः अतः सप्तात्मना योगः ज्ञानविज्ञानयोगः श्रीभगवानुवाच मय्यसक्ता मनः पाठ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञायासि तच्छृणु ज्ञानं तेऽहं सविज्ञानम् इदं वक्ष्यामि शेषतः यज्ञात्वा न पुनर्मोहं ज्ञात्वा व्याम् अवशिष्यते मनुष्याणां सहस्रेषु कश्चित् यतति सिद्धये यथा तमपि सर्वेषां कश्चिन्मां वेति तत्त्वतः भूमिरापो नलो वायुः कर्मणो बुद्धिरेव च अहङ्कार इति यं मे भिन्न प्रकृतिरस्तदा अपारेयम् इतस्त्वन्यं प्रकृतिं विधि मे परं जीवभूतं महाबाहो येदं धारते जगत् एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहं कृष्णस्य जगतः प्रभाववत् प्रलयस्तथा मतः परतमो नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वं इदं प्रोतं सूत्रे मणिगता गणा इव रसोऽहम् अप्सु कौन्तेय प्रभास्मे सासि सूर्ययोः प्राणाः सर्वद्वेदेषु शब्दके पौरुषं निषु पुण्यो गन्धः पृथिव्यं वा तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विधिपाता सनातनं बुद्धिर्बुद्ध्यात्मनम् अस्मि तेजस्तेजस्विनामहं बालं बालवतं चाहं कामरागविवर्जितं धर्मविरुद्धभूतेषु कामोऽस्मि भरतर्षभ ये चैव सात्विका भावा राजसस्तमसश्रये मता एवेति तं विद्धि नत्वाहं तेषु ते मयि
त्रिभिर्गुणामयैर्भावैरेभिः सर्वम् इदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम् दैवी ह्येषा गुणमयी ममा माया दुरत्यया मामेव ये प्रपद्यन्ते मय्यम् एतं तरन्ति चेत् नामं दुष्कृतिनो मूढा प्रपाद्यन्ते नरातमः मया यापाहृता ज्ञाना असोरं भवमाश्रितः चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन अर्थजिज्ञासुरर्थे ज्ञानी च व्रतर्षभ तेषां ज्ञानी नित्ययुक्ता एको भक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यातम् अहं च मम प्रियः उदारः सर्व एवैते ज्ञानी त्वात्मैव मे मतम् अस्ति च स हि युक्तात्मा मामेनाप्नोत्तमं गतिम् बहुनां जन्मनां मन्ते ज्ञानावान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः कामैस्तैस्तैर्हृता ज्ञानः प्रपद्यन्ते न्यदेवतः तं तं नियम्यमास्ताय प्रकृत्या नियतस्वया यो यो यं यं तनुं भक्तः श्रद्धयाचरणमिच्छति तस्याचलं श्रद्धं तमेव विद्याम्यहम् सतया श्रद्धया युक्तः तस्याराधनमीहते लभते च सदा कामान् मय्येव विहितान् हितान् अन्तवट्टु फलं तेषां तद्भावत्यल्पमेधसां देवं देवाय जोयन्ति मद्भक्ता यन्ति मामपि अव्यक्तं व्यक्तमापन्नं मन्यते मां बबुधयः परं पर्वं जानन्त ममाव्यायम् अनुत्तमं नाहं प्रकाशः सर्वस्य योगमाया समावृतः मुद्धो यं नाभिजानाति लोको मामजमव्ययं वेदाहं समिजीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि न मां तु वेद न काश्चन इच्छद्वेषः समुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गयन्ति परन्तप येषां त्वन्तर्गतं पापं जन्मानं पुण्यकर्मणं ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दुर्धर्वताः जरा मरणमोक्षस्य माम् आश्रित्य यतन्ति ते ब्रह्म तद्विदो कृष्णं तद् अध्यात्मं कर्म चाखिलं सदीभूताद्विदं दैवं मां सदीयज्ञं च ये विदुः प्रयाण काले च मां ते विदुर्युक्तचेतसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः। अर्जुन उवाच अथ अष्टमोऽध्यायः। अर्जुन उवाच किं तद् ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधिद्भूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञः कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कातं ज्ञेयोऽसि नित्यतात्मभिः। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावाद्यात्ममुच्यते भूतभावोद्भवाकारो विसर्गकर्म संज्ञितः अधिभूतं सदाभावः पुरुषश्चादिदैवतम् अधियज्ञोऽहमेवात्र देहावृतं वरा अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रयाति समद्भावं यतीनश्चात्र संशयः यं यं वापि स्मरन् भावं त्याजन्त्यन्ते कलेवरं तं तम् एवैति कौन्तेय सदा तद्भावभावितः। तस्मात् सर्वेषु कालेषु माम् अनुस्मार युध्य च मय्यर्पितमनो बुद्धिर्मामेव सम्मया अभ्यासयोगयुक्तेन येन साधन्यगामिना परमं पुरुषं दिव्यं याति पाठानुचिन्तयन् काव्यं पुराणम् अनुशासिताराम् अनीयं समस्मम् अनुस्मरेद्यः सर्वसदातारपचिन्त्यरूपम् अनित्यवर्णं तपसः परस्तात् प्रयाणकाले मनसा स्खलेन भक्त्या युक्तो योगबलेन चैव मृवोर्मध्ये प्राणम् अवेश सम्यक् शतं परं पुरुषम् उपैति दिव्यम् इदक्षरं वेद विरो विदन्ति विसन्ति यद्यतयो वितरागाः यद् इच्छन्तो ब्रह्मचार्यं चरन्ति तत्ते परं संग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोहृदिनुहृद्य च मूर्धन्याध्यात्मनः प्राणम् अस्थितो योगधारणम्
ओमित्येकासनं ब्रह्म व्याख्यान् माम् अनुसारणं यः प्रयाति च जान्देहं स याति परमं गतम् अनन्या चेतः सततं यो मां स्मरति नित्यसः तस्याहं सुलभः पाठः नित्ययुक्तस्य योगिनः ममुपेत्य पुनर्जन्म दुःखालयम् असस्वतं नभो नोपन्ति मानः महात्मानः संसिद्धिं परमं गतः आब्रह्मभुवनल्लोकः पुनरावर्तिनोऽर्जुन मामुपेत्य च कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः तत्तं युगसहस्रान्तं देहोत्राविदो जनः अव्यक्ताद्व्यक्तयः सर्वः प्रभावन्त्याः रागमे रात्यागामे प्रलीयन्ति तत्रैव व्यक्तसंज्ञते भूताग्रामस्य एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागामे वसः पाठः प्राभवत्याः रागमे परस्तस्मात् भावान्यो व्यक्तो व्यक्तात् सनातनः यस्य सर्वेषु भूतेषु नास्यश्चो न विनश्यति अव्यक्तोऽक्षर उद्युक्तस्तमहो परमं गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषः सा परः पाठः भक्त्या लाभ्यस्त्वदन्यया यस्यन्तस्तानि भूतानि येन सर्वं विनम्तरम् यत्र काले त्वनावृत्तम् आवृत्तं चैव योगिनः प्रयातायन्ति तं कालं वक्ष्यामि भरतर्षभ अग्निज्योतिरः शुक्लः सन्मसा उत्तरायणं तत्र प्रयत गच्छन्ति ब्रह्मा विरोचनः धूमो रात्रिस्तथा कृष्णः सन्मसा दक्षिणामयं तत्र चन्द्रमसं ज्योतिर्योगी प्राप्य निवर्तते शुक्लः कृष्णे कथयते जगतः शाश्वते मते एकया यातिनावृत्तम् अन्यया वर्तते पुनः नैते श्रुतिपाठक जानात् योगी मोह्यति काश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रतिष्ठम् अत्येति तत्सर्वम् इदं विदित्वा योगी परं स्थानमुपैति चाद्यम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरं ब्रह्म परमं योगो नाम अष्टमोऽध्यायः अथ नवमोऽध्यायः राजविद्याराजगुह्ययोगः श्रीभगवानुवाच इदं ते गुह्यतामं प्रवक्ष्याम्यानसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षसे शुभात् राजा विद्याराजगुह्यं पवित्रम् इदमुत्तमं प्रात्यक्षावगनं धर्म्यं सुसुखं कर्तुमव्ययम् अस्त्रदाराननः पुरुषा धर्मस्य परन्तप अप्राप्य मां निवर्तन्ते मृत्युसंसारवर्त्मनि मया ततम् इदं सर्वं जगत् अव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं तेषु उपस्थितः न च मत्स्थानि भूतानि पश्यामि योगमैश्वरं भूताप्रेन्नाच्च भूतस्थो ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमहन् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय सर्वभूतानि कौन्तेय प्रकृतिं यन्ति मामिकं कल्पक्षये पुनस्तानि कल्पापादौ विसृजाम्यहं प्रकृतिं स्वम् अवस्थाभ्य विसृजामि पुनः पुनः भूतग्रामम् इमं कृत्स्नम् अवासं प्रकृतिर्वसत् न च मां तानि कर्माणि निबद्धन्ति धनञ्जय उदासीनावरासीनम् असक्तं तेषु कर्मसु मयाद्याक्षेण प्रकृतिः सूयते सा चराचरं हेतोनानेन कौन्तेय जगद्विपरिवर्तते अवाजानाति ममामूढा मनोसीं तानुमाश्रितं परं भावम् अजानन्तो ममाभूता महेश्वरं मोघसा मोघकर्माणो मोघग्राणा विचेतसः प्रकाशिम् असुरीं चैव प्रकृतिं मोहिनीं श्रिताः भातामानस्तु मां पार्थ दैवीं प्रकृतिमाश्रितः भजन्त्यानन्यया मनसो ज्ञात्वा भूतादिम् अव्ययं सततं कीर्तयन्तो मां यतान्तश्चारुदव्रताः नामस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते नानायज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं क्रतुरहं
यज्ञ स्वादाहम् अहम् औसरं मन्त्रोऽहम् अहम् एवाज्यम् अहम् अग्नेन अहं होतं पिताहम् अस्य जगतो मता दाता पितामहः वेदं पवित्रम् ओंकारा ऋक्समा यजुरेव च कतिर्वाटा प्रभो साक्षी निवासः शरणं सुहृत् प्रभावः प्रलयस्थानं निदानं बीजमव्ययं तपाम्यहम् अहं वर्षं निग्राण्यानि उत्सृजामि च अमृतं चैव मृत्युश्च सरसत् चाहम् अर्जुन त्रैवेद्या मां स्वमापाः पुत्रा पापा यज्ञ इष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यम् आसाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् ते तं भोक्त्वा स्वर्गलोकं विशालम् क्षिण्णे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयीधर्म्यम् अनुप्रपन्ना गतागतं कामकामा लभन्ते अनन्यश्चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभयुक्तानां योगक्षेमं वहाम्यहम् येऽप्यन्यान्यान् देवता भक्ता यजन्ते श्रद्धयान्विताः तेऽपि माम् एव कौन्तेय यजन्त्या विधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु माम् अभिजानाति तत्त्वेन तस्यावन्ति चेत् यन्ति देवावृता देवान् पितॄन्यन्ति पिता पितृव्रतः भूतानि यन्ति भूतेज्य यन्ति मद्यज्ञं भीमं पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्या उपाहृतं अस्नामि प्राणतात्मनः यत्करोषि यदश्नासि यज्जुहोषि तदासि यत्तपस्यसि कौन्तेय तत्कुरुस्व मदर्पणं शुभाशुभफलैरेव मोक्षसे कर्म बन्धनैः संन्यासयोगयुक्तात्मा विमुक्तो मामुपाश्रयः समोऽहं सर्वभूतेषु न मे द्वेष्यो श्रीनप्रियः ये जानन्ति मां भक्त्या मयि तेषु चाप्यहम् अपि चेत् सुदुराचारो भजते माम् अनन्यभाक् साधुरेव समान्तावयः सम्यग् व्यवसितो प्रणश्यति क्षिप्रं भवति धर्मात्मा शाश्वतशान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति मां हि पार्थव्यपाश्रित्य येऽपि स्युः पापयोनयः स्त्रियो वैश्यस्तथा शूद्रास्तेऽपि यन्ति परं गतिं किं पुनर्ब्रह्मणा पुण्या भक्तराजर्षयस्तथा अनित्यम् असुखं लोकम् इमं प्राप्य भजस्व माम् मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु माम् एवैष्यसि युक्तैवम् आत्मानं मत्परायणः मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु माम् एवैष्यसि युक्तैवम् आत्मानं मत्परायणः मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु माम् एवैष्यसि युक्तैवम् आत्मानं मत्परायणः ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे राजविद्या राजगुह्य योगो नाम नवमोऽध्यायः। अथ दशमोऽध्यायः विभूतियोगः। श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकामया न मे विदुषुरगणा प्रभावं न महर्षयः अहमादिर्हिदेवानां महर्षीणां च सर्वशः यो माम् अजम् अनादिं च वेत्ति लोकमहेश्वरम् असम्मूढसमर्थ्येषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानम् असम्मोहः क्षमा सत्यं दमस्ततं समः सुखं दुःखं भवो भावो भयं च भयमेव च अहिंसा समता तुष्टिस्तपोदानं यशो यशः
भवन्ति भावभूतानां मत्ता एव पृथग्विधाः महर्षयः सप्त पूर्वे चत्वारो मनसस्तथा मद्भावमनसा जाता येषां लोका इमः प्रजाः एतं विभूतिं योगं च ममायो विदितत्वतः स्वविकल्पेन योगेन युज्यते न च संशयः अहं सर्वस्य प्रभवो मतः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधाभावा समन्वितः मच्चित्ता मन्गता प्राणा बोधयन्तः परस्परं कदा यन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां वचनं प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयन्ति ते तेषामेवानुकम्पार्थम् अहम् अज्ञानजं दमः नासायं यत्मना भावस्थो ज्ञानदीपेन भास्वता अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं बुधः भवान् पुरुषं शाश्वतं दिव्या आदिदेवम् अजं विभुम् अहोस्त्वां ऋषयः सर्वे देवर्षय नरस्तथा अस्तितो देवलो व्यासः स्वयं चैव प्रविशि मे सर्वम् एतद्हृतं मन्ये यन्मां वदासि केशव नाहि ते भगवान् व्यक्तिं विरोधेव न दानवः स्वयम् एवात्मनात्मानं वेत्ता त्वं पुरुषोत्तमात् भूतभावान् भूतेषु देवादेवा जगत्पते वक्तुम् अर्हस्य शेषेण दिव्याह्यात्मा विभूतयः याभिर्विभूतिभिर्लोकानि मां स्वं व्यतिष्ठसि कथं विद्यम् अहं योगिं स्वं सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतं श्रीभगवानुवाच हन्ता ते कथयिष्यामि दिव्याह्यात्मा विभूतयः प्रदण्यतः कुरु श्रेष्ठं नश्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूतास्य स्थितः अहमादिश्च मध्यं च भूतानाम् अन्त एव च आदित्यानामहं विष्णु ज्योतिषाम्राविरं सुमन् पुनीचर्मनुतम् अस्मि नक्षत्राणामहं शशि वेदानां समवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेषो यक्षरक्षसां वस्तूनां पावकश्चास्मि वेदश्चकरिणामहं पुरुषोदं च मुख्यं मां विधिपाता बृहस्पतिं सेनानीनम् अहं स्कन्दः सरासम् अस्मि सागरः महर्षीणां भृगोरहं गिरिरम् अस्म्येकम् अक्षरं यज्ञानं जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चिरात्राता सिद्धानां कपिलो मुनिः उच्चैश्रावसवास्वानां विद्धि माम् अमृतोपमम् ऐरावतं गजेन्द्राणां नराणां च नरादीपम् अयोधानम् अहं व्रजं धेनूनाम् अस्मि कामधुक् प्रजानश्चास्मि कन्दर्पः सर्पाणाम् अस्मि वासुकिः अनन्तश्चास्मि नागारं वरुणो यदा सम् अहं पितॄणाम् अरण्य चास्मि यमः संयामतम् अहं प्रह्लादश्चास्मि दैत्यानां कालः कालायताम् अहं मृगनं च मृगेन्द्रोऽहं वैनातेयश्च पक्षिणां पावनः पावतामस्मि रामशास्त्रावृतम् अहं जासानां मकरश्चास्मि श्रोतासम् अस्मि जानवी सर्गाणाम् अरिरन्तश्च मत्यं चैवाहमर्जुन अध्यात्मा विद्यानां वदः प्रवादतम् अहम् अक्षराणाम् अकारोऽस्मि द्वन्द्वः समासिकस्य च अहम् एवाक्षया कालो दताहं विस्मतो मुखं मृत्यु सर्वहरष्टाहम् उद्भवश्चाभविष्यतां किरीटिश्रीर्वक्चार्नारीणा स्मृतिर्मेधा धृतिक्षमा बृहत्समाप्तता साम्ना गायत्री छन्दसामहं मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमकारः द्यूतं चालायतम् अस्मि तेजस्विनामहं
जयोस्मि व्यवसायोस्मि सत्वं सत्त्ववतामहं ऋषीणां वासुदेवोऽस्मि पाण्डवाम् अस्मि चेतना मुनीनाम् अप्यहं व्यासुः कवीनाम् उशना कविः द्वन्द्वो दमयिताम् अस्मि नित्यम् अस्मि जिगीषतां मौनां चैवास्मि गुह्यानां ज्ञानां वदामहं यच्चापि सर्वभूतानां बीजं तदाहमर्जुन न तदस्ति विना यत्स्यान् मया भूतं चराचरं नन्तोऽसि मम दिव्यानां विभूतीनां परन्तप एषा तु देशतः प्रोक्ता विभूतिर्विस्तरो मया यद्यद् विभूतिमत्सत्त्वं श्रीमद् ऊर्जितमेव च तत्तद् एव गच्छ त्वं मम तेजों सम्भवन् अथवा बहुना तेन किं ज्ञातेन तवार्जुन विस्ताभ्याहम् इदं कृत्स्नम् एकस्मै नास्तितो जगतः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या योगो नाम 10मोऽध्यायः ओके अतः एकदशाध्यायः विश्वरूपदर्शनयोगः अर्जुन उवाच मद अनुग्रहाय परमं गुह्यमध्यात्मसंज्ञितं यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम भवप्यायौ हि भूतानां शतविस्तारसो मया तुतः मया महात्म्यामम् अपि च वयम् एवम् एतद्यथा त्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपमैश्वर्यं पुरुषोत्तम मन्यसे यदि चाक्यं मया दृष्टम् इति प्रभो योगेश्वरात् ततो मे त्वं दर्शयात्मानमव्ययम् श्रीभगवानुवाच पश्य मे पाठरूपाणि शतशोऽथ सहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यदित्यन् वसुं रुद्रान् अश्विनमनुतस्तथा बहूनि दृष्टपूर्वाणि पश्य चाराणि भारत इहैकं जगत्कृष्णं पश्य दशचराचरं मम देहे गुडाकेश यच्चान्यद् द्रष्टुमिच्छसि न तु मां साक्षये द्रष्टुम् अनेनैव चक्षुषा दिव्यं ददामि ते चक्षुर्पश्यामि योगमैश्वरम् सञ्जय उवाच एवमुक्तो ततो राजन् महायोगेश्वरो हरिः दर्शयान् आसपाटाय परमं रूपमैश्वरम् अनेकवक्त्रनायानाम् अनेकाद्भुतदर्शनम् अनेकादिव्यभाराणां दिव्यनेकोदयत्युतम् दिव्यमलयं पराधारं दिव्यकान्तानुलेपनं सर्वश्चार्यमयं देवमनन्तं विस्फुटोमुखं दिवि सूर्यसहस्रस्य भावेद्युगपदुत्थिता यदि भासादृशी सा स्यात् भासस्तस्य महात्मनः तत्रैकास्तं जगत्कृष्णं प्रविभक्तम् अनेकदा अपश्चादेव सा शरीरे पाण्डवस्तदा तदा सा विस्मयाविष्टो हृष्टारो मातरञ्जयः प्रणम्य शिरसा देवीं कृताञ्जलिरपस्तथा अर्जुन उवाच पश्यामि देवं स्तव देवदेहे सर्वं सदा भूतविशेषसङ्गान् ब्रह्माण्डमीशं कमलासनास्तं ऋषिंश्च सर्वान् ऊर्गंश्च जीव्यान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वं सर्वतोऽनन्तरूपं नन्तं न मत्तं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूपा किरीटिनं गारिनं चाक्रिनं च तेजोराशिं सर्वतोदीप्तमान्तं पश्यामि त्वं दुर्निक्षयं समन्तात् निप्तानलकाद्युतिमप्रमेयम् त्वमस्करं परं वेदितव्यं त्वमस्य विश्वस्य परं निदानं त्वमव्ययः शाश्वतो धर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यात्मम् अनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वं दीप्ता हुताशवक्त्रं स्वतेजसा विश्वम् इदं तपन्तम् रूपं महत्ते बहुवक्त्रनेत्रं महाबाहुरूपादं बाहूदरं बाहूदमष्टकर्णालं दृष्ट्वा लोकप्रव्यथितस्ततः नाभस्पृशं दीप्तमनेकवर्णं व्यातानां
दीप्तवैशालनेत्रं दृष्ट्वा हि त्वं प्रव्यतीतन्तरात्मा तृतीयं न विन्दामि समं च विष्णो दंष्ट्राकारालानि च ते मुखानि दृष्ट्वैव कालानालसनि बनि च दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवास अमी च त्वं दातराष्ट्रस्य पुत्राः सर्वे सहैव वारिपलासङ्गैः भीष्मो द्रोणसुतपुत्रस्तथासु सहस्माद्यरपि योद्धमुखैः वक्त्राणि ते त्वरामना विसन्ति तमष्टकालानि भयानकानि केचित् विलग्ना दशन्तरेषु सदृश्यन्ते चरन्तेरुत्तमाङ्गैः चितानरेणं बहवम्बुवेगाः समुद्रम् इव विमुखा द्रवन्ति तदा तवामि नरलोकवीरा विसन्ति वक्तानि ज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गा विसन्ति नासाय समुद्रवेगाः तथैव नासाय विसन्ति लोकाः तवापि वक्तानि समुद्रवेगाः जित्वा साट्रमुस्वराजं समुद्रं मयैव ते निहत्य पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथा यान् अपि योद्धवीरान् मया हतं त्वं जहिमां व्यतिष्ठ युद्धस्व चेतासि रणे सपत्तान् सञ्जय उवाच एतत् श्रुत्वा वाचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णं स गद्गदं भीतभीतः प्रणम्य अर्जुन उवाच स्थाने ऋषिकेश तव प्रकीर्त्या जगत्प्रहस्यात्तनुजानते च रक्षामि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गाः कस्माच्च तेन नामजेन् महात्मान् गरीयसे ब्रह्मणोऽप्यादिकर्ते अनन्तदेवेश जगन्निवास त्वमस्करं सरसत् तत्परं यत् त्वमादिदेव पुरुषा पुराणस्त्वमस्य विश्वस्य परं निदानं वेदस्य वेदं च परं च धाम त्वया ततं विश्वमनन्तरूपम् वायुर्यमोऽग्निर्वरुणस्य शङ्काः प्रजापतिस्त्वं प्रतिपामहश्च नमो नमस्ते सुसहस्रकृत्वाः पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तात् अथ पृष्ठतस्ते नमस्तुते सर्वत एव सर्वाः अनन्तवीर्यामितविक्रमस्त्वं सर्वं साप्नोषि ततोऽसि सर्वाः सखेति मत्वा प्रसवं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं यच्चावः सत्यं वसत्कृतोऽसि विहारशय्यासनभोजनेषु एकोत्तविपाचित तत्समक्षे त्वम् अहम् अप्रमेयं पितासि लोकस्य चराचरस्य त्वम् अस्य पूज्यश्च गुरोर्गरीयान् न त्वत्समोऽस्त्याभिद्यादिककुतोऽन्यो लोकत्रयेऽप्यप्रतीव प्रभावा तस्मात् प्रणम्य प्रणिधायाकायं प्रसाद्ये त्वमहमीशमीड्यं पितेव पुत्रस्य सखेव साख्युः प्रियप्रियायार्हसि देव सोढुम् अदृष्टपूर्वं निषितोऽस्मि दृष्ट्वा भयेन च प्रव्रजितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास किरीटीरं गारिनं चक्रहस्तम् इच्छामि त्वं सर्वद्रष्टुम् अहं तदैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शनात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वरन्येन न नष्टपूर्वं न वेदयज्ञाध्यायनेनादनायेन न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपसाख्यहं लोके नष्टं त्वरन्येन कुरु प्रवीर मत्ते व्यथा विमोदभाव दृष्ट्वा रूपं घोरमिद्रन्ममेदं व्यपेतपीडितः मनः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य सञ्जय उवाच इत्यार्जुनं वासुदेव ततोक्त्वा स्वकं रूपं दर्शयामास भूय असस्वयम् आस च भीतमेनं भूत्वा पुनः सौम्यमापुर्महात्मा अर्जुन उवाच दृष्ट्वेदं मनसं रूपं तव सौम्यं जनार्दन इदानीमस्मि सर्वथा सचेतः प्रकृतिं गता श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्टवानसंयमेन देवा आप्यसि रूपस्य नियतं दर्शनाकाङ्क्षिणः
नाहं वेदेन तपसा नादनेन न चेज्जया साख्या हेवं विरोधष्टं दृष्टवान् असि यम्यता भक्त्या मां त्वन्यया साख्या अहम् एवं विरोचन ज्ञातुं द्रष्टुं च तत्त्वेन प्रविष्टुं च परन्तप मत्कर्म कृन्मत्परमो मद्भक्तः सङ्गविवर्जितः निवैरः सर्वभूतेषु यः सदा मुक्त एव सः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनयोगो नाम 11 अध्यायः। अथ 12 अध्यायः भक्तियोगः। अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वं पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्तस्तमामताः ये तोऽक्षरम् अनिर्देशम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवं सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूता हि ते रतः क्लेशोऽधिकतरस्तेषाम् अव्यक्तसक्तचेतसः अव्यक्ता हि गते दुःखं देहवद्विरभयप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परः अनन्येनैव योगेन मां ध्यायन्तः उपासते तेषामहं समुद्धर्तः मृत्युसंसारसागरात् भवामि नचिरात् पाठः मय्यावेशित चेतसां मयि भवन आरस्व भयबुद्धिं निवेशय विवसिष्यति मय्येव अत ऊर्ध्वं न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामि चाप्तं धनञ्जय अभ्यासे प्रसयमर्तोऽसि मत्कर्म परमो भव मदर्थम् अपि कर्माणि कुर्वन् सिद्धिम् अवाप्स्यसि अचेतरप्यशक्तोऽसि कर्तुं मद्योगमाश्रयः सर्वकर्मफलत्यागं तदा कुरु यथात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानाद् विशिष्यते ज्ञानात् कर्मफलत्यागस्त्यागचान्तरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखः सुखाक्षमी सन्तुष्टः सततं योगी यथात्मार्जितनिश्चयः मय्यर्पितमनो बुद्धिर्यो मद्भक्तः स मे प्रियः यस्मात् नोद्विजचेत् लोकान्नोद्विजते च यः हर्षमर्षभयोद्वेगैर्मुक्तो यस्य च मे प्रियः अनुमेक्षः शुचिः दक्षः उदासीनो गुतव्यदः सर्वारम्भः परित्यागी यो मद्भक्तः स मे प्रियः यो न दृश्यते न दृश्यते न शोचनीय न काङ्क्षती शुभाशुभः परित्यागी भक्तिमान्यः स मे प्रियः समस्तशत्रौ च मित्रे च तदातां तदामानापमानयोः शीतोष्णः सुखदुःखेषु समसङ्गः विवर्जितः तुल्यनिन्दास्तुतिर्मौनि सन्तुष्टो येन केनचित् अधिकैरस्य मतिर्भक्तिमन् मे प्रियो नरः ये तु धाम्यामृतमिदं यथोक्तं पर्युपासते श्रद्धदाना मत्परमा भक्तस्तेतीव मे प्रियः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम 12 अध्यायः। हरे कृष्णा। तो आप लोगों को जो बच्चे लोग हैं सबको बुलाइए थोड़ा आगे तो कुछ सीखेंगे ना तो सबका कम ईशान कम हियर तो ये इधर भी जितना बच्चे हैं सबको बुलाओ थोड़ा बच्चे लोगों को बुलाओ है अंदर है 3-4 लोग हैं अंदर मत बिठाओ हाँ सबको इधर लेकर आओ यहाँ पे भाई यहाँ बैठा गर्मी लगेगा सबको बुलाओ कॉल हियर इट्स अ फायरप्लेस Sit down, please. उसको दो कुछ हवन सामग्री दो सबको हवन सामग्री पकड़ो ओके स्टार्ट अथ त्रयोदशाध्यायः क्षेत्रक्षेत्रज्ञयोगः अर्जुन उवाच प्रकृतिं पुरुषं चैव क्षेत्रं क्षेत्रज्ञमेव च एतद्वेदितुमिच्छामि ज्ञानं ज्ञेयं च केशव श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रम् इत्याभिधीयते एतद्यो वेदितं प्राहुः क्षेत्रज्ञ इति तं विदः क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत क्षेत्रक्षेत्रज्ञयोरेवं यत्तज्ज्ञानं मतं मम तच्चेत्रं यच्च यदृक् च यद्विकारे यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमाद्भिर्विनिश्चितैः महाभूतानि
चान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचरः इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतनाजितिः एतच्चैत्रं समासेन सविकारमुदाहृतम् अमानित्वं मदं भित्वम् अहिंसा शान्तिरार्जवम् आचार्योपसरं सौचं स्थैर्यमात्मा विनिग्रहः इन्द्रियार्थेषु वैराग्यम् अनाहङ्कार एव च जन्म मृत्योजरा व्याधि दुःखदोषानुदर्शनो आसक्तिरनभिस्वङ्गः पुत्रदारा गृहादिषु नित्यं च समचित्वत्वम् इष्टानिष्टोपपत्तिषु मयि चानन्ययोगेन भक्तिरव्याविचारिणी विविक्तदेशसेवितम् अरात्यर्जुन संसदि अध्यात्माज्ञाननित्यात्वं तत्त्वज्ञानात्तदर्शनम् एतज्ज्ञानम् इति प्रोक्तम् अज्ञानं यरतोऽन्यथा ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वं परम नो अश्नुते अनादिमत्परं ब्रह्म न सत्तं न सदुच्यते सर्वथा पाणिपारं तत् सर्वतोक्षि सुरोमुखं सर्वथा श्रुतिमल्लोके सर्वम् आवृत्य तिष्ठसि सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तृ च बहिरन्तश्चभूतानाम् अचारं चरम् एव च सूक्ष्मतत्त्वज्ञेयं दूरास्तां चान्तिके च तत् अविभक्तं च भूतेषु विभक्तम् इव च स्थितं ब्रह्मभूतावात्र च तज्ज्ञेयं ग्रासीष्णु प्रापविष्णु च ज्योतिषाम् अभितज्ज्योतिस्तमसः प्रमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य वास्ति विस्तृतम् इति क्षेत्रं तदा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्ते एतद्विज्ञाय मद्भवायोपपद्यते प्रकृतिं पुरुषं चैव विद्यनादि उभावपि विकटांश्चागुणांश्चैव विद्या प्रकृतिसम्भवान् कार्यकारणकर्तृत्वे हेतु प्रकृति उच्यते पुरुष सुख दुःखानां भोक्तृत्वे हेतुरुच्यते पुरुष प्रकृतिस्थो हि भोक्ते प्रकृतिजन्यगुणान् कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु उपादिष्टानुमन्तः च पाठभोक्ता महेश्वरः परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि नाशः भूयोऽपि जायते ज्ञानेनात्मानि पश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन च परे अन्ये त्वेवम् अजानन्तः श्रुत्वान्येभ्य उपासते तेऽपि चातीतरन्त्येव मृत्युं श्रुतिपरायणः यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमं क्षेत्रं क्षेत्रज्ञसंयोगात् तद्विद्धि परतर्षभ समं सर्वेषु भूतेषु तिष्ठान्तं परमेश्वरं विनश्यत्वा विनश्यन्तं या पश्यति स पश्यति समं पश्यन् हि सर्वत्र समावस्थितमीश्वरं नाहि नास्त्यात्मनात्मानं ततो यति परं गतिं प्रकृतेव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तदात्मानम् अकर्तनं स पश्यति यदा भूतापृथग्भावम् एकस्तमनुपश्यति तथा एवं च विष्टारं ब्रह्म सम्पद्यते तदा अनादित्वन्यगुणत्वात् परात्मात्मयमावयः शरीरस्तु विकौन्तेय न कुनोति न लिप्यते पिता सर्वगतं सौक्ष्म्यात् आकाशं नोपलीप्यते सर्वत्रावस्थितो देहे तदात्मानोपलीप्यते पिता प्रकाशयत्येकः कृष्णं लोकम् इमं रविः क्षेत्रं क्षेत्रे तथा कृष्णं प्रकाशयति भारत क्षेत्र क्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा भूता प्रकृतिर्मोक्षं च ये विरोयान्ति ते परम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्रक्षेत्रज्ञयोगो नाम त्रयोदशोऽध्यायः। अथ चतुर्दशोऽध्यायः। श्रीभगवानुवाच परं भूय प्रवक्ष्यामि ज्ञाननं ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परं सिद्धिम् इतो गतः इदं ज्ञानम् उपाश्रित्य मां साधर्म्यमागतः सर्गेऽपि नोपजायन्ते प्रलयेन विदन्ति च मम योनिर्महद्ब्रह्म तस्मिन् गर्भं ददाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्त्यः तासां ब्रह्मा महद्योनिरहं बीजप्रदपितः सत्त्वं राजस्तम इति गुणप्रकृतिसम्भवा निबध्नन्ति महाबाहो देहे देहिनमव्ययं तत्र सत्त्वं निर्मलत्वात् प्रकाशकम् अनामयं सुखसङ्गेन बध्नाति ज्ञानसङ्गेन च नघ
रजो रागात्मकं विद्धि तृष्णसङ्गसमुद्भवं तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनं तपस्तज्ञानजं विद्धि मोहनं सर्वदेहिनं प्रमादालस्य निद्राभिः तन्निबध्नाति भारत सत्त्वं सुखे सञ्जयति रजः कर्माणि भारत ज्ञानमावृत्य च्युतमः प्रमादे सञ्जयत्युत रजस्तमश्चापि भूय सत्त्वं भवति भारत रजसत्त्वं तमश्चैव तमसत्त्वं रजस्तदा सर्वद्वारेषु देहेऽस्मिन् प्रकाशो उपजायते ज्ञानं यदा तदा विद्याद्विवृद्धं सत्त्वमित्युदा लोभप्रवृत्तिरारम्भः कर्मारम्भ अस्मः स्पृहा रजस्येतानि जायन्ते विवृद्धे परतर्षव अप्रकाशो प्रवृत्तिश्च प्रमादो मोहः एव च तमस्येतानि जायन्ते विवृद्धे परतर्षव यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदोत्तमविदां लोकान् अमलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गीषु जायते तथा प्रलीनस्तमसि मोदयोनिषु जायते कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलं सत्त्वात् सञ्जायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्तः मध्ये तिष्ठन्ति राजसः जगन्यगुणवृत्तिस्थः अधो गच्छन्ति तामसः मन्यान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपस्थिति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति गुणानेतानतीत्यत्रिन् देहि देहा समुद्भवं जन्म मृत्योजरा दुःखे विमुक्तो मृतमश्नुते अर्जुनोवाच कालिङ्गीस्त्रीन् गुणानेतः अतितो भवति प्रभो किमचारः कथांश्चैतान् त्रीन् गुणानति वर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव नाद्वेष्टि सम्प्रवृत्तानि नानिवृत्तान्ति केशव उदासीना वरासीनं गुणयो न विचाल्यते गुणैर्वर्तन्त इत्येवं यो वतिष्ठति नेङ्गते मनापमानयोस्तुल्य तुल्यमित्तादिपाक्षयोः सर्वारम्भः परित्यागी गुणातीतस्य उच्यते मां च यो व्यभिचारेण भक्तियोगेन सेवते स गुणान् समितित्येतन् ब्रह्म भूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्य वयस्य च शाश्वतस्य च धर्मस्य सुखैकैकान्तिकस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे चतुर्दशोऽध्यायः। अथ पञ्चदशोऽध्यायः पुरुषोत्तमयोगः। श्रीभगवानुवाच ऊर्ध्वमूलम् अधःशाखम् अश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदविद अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्राबलाः अधश्चमूलानि निसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह ततोपलभ्यते नान्तो न चादे न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरुद्धमूलम् असङ्गशस्त्रेण दृढेन चित्वा तथा पदं तत्परिमार्जितव्यं यस्मिन् गता न निवर्तन्ति भूयाः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ते प्रसृता पुराणी निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञा गच्छन्ति मुदा पदमव्ययं तत् न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवभूते जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चापि उत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वासयात् श्रोत्रं चक्षुस्पर्शनं च रसनं ग्राहमेव च अधिष्ठाय मनष्ठाय विषयानुपसेवते उत्क्रामन्तं स्थितं वापि मुण्डानं वा गुणान्वितं विमोदानान् पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तो प्रकृतात्मानो नैनं पश्यन्ति चेतसः यद् तेजो जगद्भास्यते किलं यच्चन्द्रमसि यच्चाग्नो तत्तेजो विद्यमामकम् गामाविश्या च भूतानि धारयाम्यहं मोजसा पुष्णामि चौषधि सर्वसमभूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदिसंविष्टमतस्मितज्ञानमपोहनं च वेदैश्च सर्वे अहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहम्
द्वौ पुरुषौ लोके सराष्टाक्षर एव च सर्वाणि भूतानि कूटक्षर उच्यते यस्मात् चरमतीतोऽहम् अक्षरात् अपि चोत्तमः तस्मिन् लोके वेदे च प्रतितः पुरुषोत्तमः यो मामेवम् असम्मोदो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदम् उक्तं मया नघ एतद् बुद्ध्वा बुद्धिमान् सत्कृतकृतस्य भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे 15 अध्यायः पुरुषोत्तमयोगः अथ 16 अध्यायः दैवासुरसम्पद्विभागयोगः श्रीभगवानुवाच अभयं सत्त्वसंशुद्धिर्ज्ञानयोगा व्यवस्थितिः धनं धामश्च यज्ञश्च स्वादयस्तप आर्जवम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनं दया भूतेष्वलोलूपं माधवं हिरिरचापलं चेदक्षमद्रितशौचम् अद्रोहो नातिमानिता भवन्ति सम्बलं देवीम् अभिजातस्य भारत दम्भो दर्पोऽभिमानश्च क्रोधः पार्युष्यमेव च अज्ञानं चापि जातस्य पाठसम्पदमासुनिम् दैवी संपद विमोक्षाय निबन्धा या श्रीमता मासुचौ संसदं दैवीम् अभिजातोऽसि पाण्डवा द्वौ सर्गलोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरसः प्रोक्ता आसुरं पाठमे शृणु प्रवृत्तिं च निवृत्तिं च जनाना विररासुरः न शौचं नापि चाचारं न सत्यं तेषु विद्यते असत्यम् अप्रतिष्ठं ते जगद् आहुरनीश्वरम् अपरस्पर सम्भूतं किमन्यत् किमहैतुकम् एतां दृष्टिम् अवस्ताभ्य नाष्टान्मनोल्पबुद्धयः प्रभवन्त्युग्रकर्माणः शयाय जगतो हितः कामाम् आश्रित्य दुष्पोदं दम्भमानमदन्वितः मोहात् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः चिन्ताम् अपरिमेयं च प्रलयन्तम् उपाश्रितः कामापभोगपरमा एतावत् इति निश्चयः असापासा सजर्बद्धा कामक्रोधपरायणः इहन्ते कामभोगार्थम् अन्यनेनाथ संशयम् इदमद्य लब्ध्वम् इमं प्राप्स्ये मनोरथम् इदमस्तिदमापि मे भविष्यति पुनर्जन्म असो मया हतः शातुर्हदस्य च परान् अपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आद्योऽपि जवनान् अस्मि कोऽन्यस्ति सदृशो मया यक्षे दास्यामि मोदस्य इत्याज्ञानविमोहितः अनेकचित्तविभ्रान्तः मोहजलसमावृतः प्रसक्तः कामभोगेषु पतन्ति नरकेषु च आत्मसम्भवितस्तब्धधनारमाणा मदन्विताः यजन्ते नाम यज्ञैस्तदम्भेन विधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संस्थितः मान्मप्रदेहेषु प्रद्विसन्तुर्विसूहिकः तरहं द्विषदः क्रूरं संसरेषु नराधमं शिवान् निदर्शमान् शुभान् आसुरीष्वेव योनिषु त्रिविधं नरकास्येदं दूरं नाशनमात्मनः कामक्रोधस्तथा लोभास्तस्मात् एतत्त्रयं त्यजेत एतैर्विमुक्तः कौन्तेय त्वमोद्वारिष्टभेदनः आचार्यात्मानश्रेयात् ततो यति परं गतिम् यशास्त्रविमुत्सृज्य वर्तते कामकारसः न स सिद्धिमवाप्नोति नासुखं न परं गतिम् तस्मात् शास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्राविनानोक्तं कर्म कर्तुमिहार्हसि ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभागयोगो नाम 16 अध्यायः अथ 17 अध्यायः श्रद्धत्रयविभागयोगः अर्जुन उवाच ये शास्त्रविमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वम् अहो रजस्तमः श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहीनं सा स्वभावजा सात्विकी रजसी चैव तमसी चेति तं शृणु सत्त्वानुरूप सर्वस्य श्रद्धा भवति भारत श्रद्धामयोऽयं पुरुषो यो यच्छन्तः एव सः यजन्ते सात्विका देवान् यक्षा रक्षास्मि राजसः प्रेतान् भूतागणांश्चान्ये यजन्ते तमसाग्जनः असस्त्राविहितं घोरं तभायन्ते ये तपोजनाः दम्भाहङ्कार संयुक्ताः कामरागबलान्विताः
आयुस्सत्त्वबलारोग्य सुखप्रीतिविवर्धनः रसाय स्निग्धः स्थिरा हृदया आहारः सात्विकः प्रियः कट्वं लालावनत्युष्णा तिक्षा रुक्षा विराहिणः आहारा राजसे येस्त दुःखशोकामयप्रदाः तथा यावं गतारासं पुरीपर्युषितं च यत् उच्छिष्टमपि च मेधं भोजनं तमसा प्रियम् अफलाकाङ्क्षिभिर्यज्ञो विदिष्टो य युज्यते यष्टवाम एवेति मनाः समादाय सात्विकः अभिसन्धाय तु फलं दम्भार्थम् अपि चैव यत युज्यते भरतः श्रेष्ठः तं यज्ञं विधिराजसं विधिहीनम् असृष्टानं मन्त्रहीनम् अदाक्षिणं श्रद्धाविहारितं यज्ञं तमसं परिचक्षते देवा द्विजा गुरु प्रज्ञा पूजानं सराचरं ब्रह्मचार्यम् अहिंसा च शरीरं तप उच्यते अनुद्वेगाकरं वाक्यं सत्यं प्रियाहितं च यत् स्वाध्यायाभ्यसनं चैव वन्मयं तप उच्यते मलप्रसादः सौम्यत्वं मौनाम् आत्मा विनिग्रहः भवसंशुद्धिः इत्येतत् तपोमानसमुच्यते श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचाक्षते सत्कारमानपूजातं तपोदम्भेन चैव यत् क्रियते तद् इह प्रोक्तं राजसं चलम् अध्रुवं मोदग्राहेणात्मनो यत् पीडाय क्रियते तपः परास्योत्सनादातं वा तत्तमसमुदाहृतम् दताव्यम् इति यद्दानं दीयते नोपकारिणे देशकाले च पत्रे च तद्दानं सात्विकं स्मृतं यत्तु प्रात्युत्करातं वा फलम् उदास्य वा पुनः दीयते च प्रक्लिष्टं तद्दानं राजसंस्मृतम् अदेशकाले यद्दानम् अपरेत्रेभ्यश्च दीयते असत् कृतम् अवज्ञातुं तत्तमसमुदाहृतम् ॐ तत्सदिति निर्देशो ब्रह्मणस्त्रिविधस्मृतः ब्रह्मणस्तेन वेदश्च यज्ञश्च विहितः पुनः तस्मात् ओमित्युदाहृत्य यज्ञदानतपक्रियाः प्रवर्तन्ते विधानोक्तः सततं ब्रह्मपारिणम् तदित्याज्ञाभिसन्धाय परं यज्ञातपक्रियाः दानक्रियास्तविवद्धः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रजुह्यते प्रशस्ते कर्मणि तथा सच्चब्दः प्रयता युज्यते यज्ञे तपसि दाने च स्थितिः सद् इति चोच्यते कर्म चैव तदातीयं सद् इत्येव विधीयते अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असद् इत्युच्यते पाठं न च तत्प्रेत्य न इह ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे शब्दत्रयविभागयोगो नाम 17 अध्यायः। अष्टादश अध्यायः मोक्षसंन्यासयोगः। अर्जुन उवाच सन्न्यस्यस्य महाबाहो तत्त्वमिच्छामि वेदितं त्यागस्य ऋषिकेश पृथक्केशि निषूदन। श्रीभगवानुवाच काम्यानां कर्मणां न्यासं सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचाक्षरः त्याज्यं दोषावदित्येते कर्म प्राहुर्मनीषिणः यज्ञदानतपः कर्म न त्याज्यम् इति चापरे निश्चयं शृणु मे तत्र त्यागे भरतसत्तम त्यागो हि पुरुषः व्यग्रात् त्रिविधः सम्प्रकीर्तितः यज्ञदानतपः कर्म न त्याज्यं कार्यमेव तत् यज्ञोदानं तपश्चैव पावनानि मनीषिणम् एतन्यापि कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमं निरतस्य सन्न्यासः कर्मणो नोपपद्यते मोहात् तस्य परित्यागः तमसा परिकीर्तितः दुःखमित्येव यत्कर्म कायक्लेशः भयत्यजे सा कृत्वा रजसं त्यागं नैव त्यागफलं लभेत कार्यम् इत्येव यत्कर्म नियतं क्रियते अर्जुन सङ्गं त्यक्त्वा फलं चैव सा त्यागः सात्विको मतः।
अभी भोग लगा लो। न द्वेष्टा कुलसम कर्म कुलसे नानुसज्जते त्यागी सत्त्वा समाविष्टो मेधावी चिन्न संशयः न हि देहावृता साक्यं त्यक्तुं कर्मण्यशेषतः यस्तु कर्मफला त्यागी सत्यागीत्याभिधीयते अनिष्टम् इष्टमिष्टं च त्रिविधं कर्मणा फलं भवत्यात्यागिनं प्रेत्य नाट्ये सन्न्यासिनं क्वचित् पञ्चैतानि महाबाहो कारणानि निबोध मे सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानं तथा कर्ता कारणं च पृथग्विधं विविधश्च पृथक् श्रेष्ठा दैवं चैव पञ्चमम् शरीरवन्मनोवीर्यात् कर्म प्रारभते नरः न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्यन्त्याकृतबुद्धित्वात् न स पश्यति दुर्मतिः यस्य नाहं कृतो भावो बुद्धिर्यस्य निलिप्यते हत्वा पीसा इमान् लोकान् हन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म कोदना कारणं कर्म कर्तेति त्रिविधा कर्म संग्रहः ज्ञानं कर्म च कर्ता च त्रिदैव गुणभेदतः प्रोच्यते गुणसंख्यान यथा वक्तृणुतान्यहम् सर्वभूतेषु येनैकं भवम् अव्ययमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विराजसं सत् पृथक्त्वेन तु यज्ज्ञानं नानाभावं पृथग्विधान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विराजसं यत्तु कृत्स्नावदेकास्मिन् कार्ये सक्तम् अहेतुकम् अथावर्तावरल्पं च तत्तमासमुदाहृतं नियतं सङ्गरहितम् अरागद्वेषतकृतम् अफलाप्रेप्सुना कर्म यत्तत्सात्मकमुच्यते यत्तु कामेस्पुनः कर्म साहङ्कारेण वा पुनः क्रियते बाहुलायासं तद्राजासम् उदाहृतम् अनुबन्धं क्षयं हिंसाम् अनपेक्षा च पौरुषं मोहात् आरभ्यते कर्म यत्तत्तामसमुच्यते मुक्तः संगो नहं वारि मृत्युसह समन्वितः सिद्ध्या सिद्ध्यो निर्विकारः कर्तसात्मक उच्यते रागी कर्मफला प्रेप्सो लुब्धहिंसात्मको शुचिः हर्षशोकान्वितः काटा राजसा परिकीर्तितः अयुक्ता प्रकृतशब्दः सदो निष्कृतकोलसः विषादी दीर्घसूत्री च कर्ततामस उच्यते बुद्धिर्भेदं ततश्चैव प्रोच्यमानम् अशेषेण गुणातस्त्रिविधं शृणु पृथक्त्वेन धनञ्जयात् प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वेत्ति बुद्धिः सा पतराजसी जया धर्मम् अधर्म्यं च कार्यं च कार्यमेव च अयात्तत्वत् प्रजानीति बुद्धिः सा पतराजसी अधर्मं धर्ममिति या मन्यते तामसावृतं सर्वतान् विपरीतं च बुद्धिः सा पततामसी धृत्याद्ययादरायाते मनः प्राणेन्द्रियक्रियाः योगेन व्याभिचारिण्या धृतः सा पट्ट सात्विकी या तु धर्मकामाता धृत्यदारायते अर्जुन प्रसंगेन फलं काक्षी धृतः सा पट्ट राजसी या स्वाप्नं भयं शोकं विषादं भारमेव च न विमुञ्चति दुर्मेधः धृतः सा पट्ट राजसी सुखं त्विदानीं त्रिवेदं शृणु मे भरतर्षभ अभ्यासरमते यत्र दुःखान्तं च निगच्छति यद्यग्रे विषम् इव परिणामे मृतोपरं तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजं विषयेन्द्रिय संयुगं यद्यग्रे मृतोपरं परिणामे विषम् इव तत्सुखं राजसंस्मृतं यदग्रे चानुबन्धे च सुखं मोहनमात्मनः यदालस्य प्रमाणोतं तत्तामासमुदाहृतं न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्त्वं प्रकृतिजन्मुक्तं यदेभिः स्यात्तिभिर्गुणैः ब्राह्मणा क्षत्रिया विसंशुद्धानं च परन्तप कर्माणि विभक्तानि स्वभावप्राप्तिभिर्गुणैः समोधर्मस्तपः शौचं सन्तिराजर्वमेव च ज्ञानं विज्ञानमस्तिक्यं ब्रह्मकर्म स्वभावजं शौर्यं तेजोदिजदक्षं युद्धे चाप्यपलायनं दानमीश्वरभावश्च सत्यं कर्म स्वभावजं कृषि गोरक्षवाणिज्यं वैश्यकर्म स्वभावजं परिचर्यात्मकं कर्म शुद्धस्यापि स्वभावजं स्वे स्वे कर्मण्यपरिता संसिद्धिं लभते नरः स्वे कर्म निरतसिद्धिं यदा विन्दति तच्छृणु इति प्रवृत्तिर्भूतानां येन सर्वम् इदं ततं स्वकर्मणातमभ्यर्च्य सिद्धिं विन्दन्ति मानवाः श्रेयान् स्वधर्म विगुणः परो धर्म स्वनुष्ठितः स्वभावनियतं कर्म कुर्वन्नप्नोति कल्पसम्
सहजं कर्म कौन्तेय सादोषमपि न त्यजेत् सर्वं बाहिरोषेण डोबेनाग्नेन इवावृतः असक्ता बुद्धिः सर्वत्र जितात्मा विगतस्पृहः नैष्कर्म्यसिद्धिं परमं सन्न्यस्येनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्मा तदा नोति निबोध मे समासेनैव कौन्तेय निष्ठज्ञायासि या परा बुद्ध्या विसूरया युक्तो धृत्यात्मानं नियम्य च शब्दादीन् विषयं त्यक्त्वा रागाद्वेषविरस्य च विविक्तसेविलावासी यदा वक्रमानसः ध्यानयोगापरो नित्यं वैराग्यं समपर्षितः अहङ्कारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममः सन्तं ब्रह्मभूयाय कल्पते ब्रह्मभूतप्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते परं भक्त्या माम् अभिजानाति यावान्यष्टास्मि तत्त्वतः ततो मम तत्त्वतो ज्ञात्वा विचारे तदनन्तरं सर्वकर्मण्यपि सदा कुर्वनो मद्व्यपश्चयः मत्प्रसादत्वाप्नोति शाश्वतां परमव्ययं चेतसा सर्वकर्माणि मयि सन्न्यास्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तस्य सम्भवात् मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तदीयसि अतः चतुरहङ्कारः नाशोऽस्यसि विनाश्यसि यदहङ्कारमाश्रित्य नायोत्स्य इति मन्यसे मिथ्यैष व्यवसायस्ते प्रकृतिस्त्वां नियुक्सिति स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुं नेजसि यन्मोहः करीषस्ववसोऽपितात् ईश्वरः सर्वभूतानां हृद्देशेषु न तिष्ठति भ्रामयन् सर्वभूतानि यन्त्ररूढानि मायया तमेव सारं गच्छ सर्वभावेन भारत तत्प्रसादात् परं शान्तिं सारं प्राप्स्यसि शाश्वतम् इति ते गुह्यताम् इति ते ज्ञानमख्यातं गुह्यात् विमर्शेतादिशेषेण यथेच्छसि तथा कुरु सर्वगुह्यातमं भूय शृणु मे परमं वचः ईशोऽसि मे दृढम् इति ततो वक्ष्यामि ते हितम् मन्मना भव मद्भक्तो मन्याजी मां नमस्कुरु माम् एवैष्यासि सत्यं ते प्रतिजाने प्रियोऽसि मे मन्मना भव मद्भक्तो मन्याजी मां नमस्कुरु माम् एवैष्यासि सत्यं ते प्रतिजाने प्रियोऽसि मे मन्मना भव मद्भक्तो मन्याजी मां नमस्कुरु माम् एवैष्यासि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वं सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वं सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वं सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं ते न तपसाख्या न भक्ताय कदाचन न च शुश्रूषवे वाचम् न च माम्योऽभ्यसूयति य इदं परमं गुह्यं मद्भक्तेष्वापि दस्यति भक्तिं मयि परं कृत्वा मामेव सस्य सम्मया न च तस्मान् मनुष्येषु कश्चन मे प्रियकृतः भविता न च मे तस्मात् अन्यप्रियतरो भुवि अरेष्यते च या इमं धर्म्यं संवादम् आवयोः ज्ञानयज्ञेन तेनाहम् इष्टस्यामिति मे मतिः श्रद्धावान् अनसूयस्ते शृणुयान् अपि यो नरः सोऽपि मुक्तस्य बल्लोकान् प्राप्नुयात् पुण्यकार्यं कच्चित् एतच्चिदं त्वयैकाग्रेण चेतसा कच्चित् अज्ञानसम्मोहः परास्तस्ते धनञ्जय अर्जुनोवाच नष्टो मोहस्मृतिर्लब्धा त्वत्प्रसादात् मयाच्युता स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव सञ्जयोवाच इत्याहं वासुदेवस्य पार्थस्य च महात्मनः संवादमिमम् आश्रौषाम् अद्भुतं रोमहर्षणम् व्यासप्रसादात् श्रुतवान् एतत् गुह्यम् अहं परं योगं योगेश्वरात् कृष्णात् साक्षात् कथयता स्वयं राजान् संस्मृत्य संवादम् इमम् अद्भुतं केशवार्जुनस्य पुण्यं हृष्यामि च मुहुर्मुहुः तच्च संस्मृत्य रूपम् अत्यद्भुतं हरेः विस्मयो मे मतं राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वर कृष्ण यत्र पाठार्जुनोदर तत्र श्रीव्रजयोर्भूते ध्रुवानीतिर्मतिर्मम यत्र योगेश्वर कृष्ण यत्र पाठोदनोदय तत्र श्रीविजयोर्भूते ध्रुवानीतिर्मतिर्मम ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे मोक्षसंन्यासयोगो नाम 18 अध्यायः।